नमो नमः भवतां हार्दं स्वागतं सुस्वागतं। एषः नवनालंदा महाविहार विश्वविद्यालयः। अत्र अहम् उपस्थितः अस्मि बहुशोभनम् एतत् भवनम् सुंदरः विश्वविद्यालयः मनोहरः। पश्यन्तु भवन्तः एषः आचार्य नागार्जुन भवनम्। अहम् मामपि दर्शयामि। अहमत्र उपस्थितः अस्मि। मम बहु प्रमोदः जायते। पश्यन्तु एषः विश्वविद्यालयः बिहारप्रदेशे अस्ति। भवन्तः यदा कदाचित् अत्र आगच्छन्तु। अत्र आगत्य संस्कृतं अन्यान् विषयान् च सम्यक् रूपेण पठन्तु।